श्री नृसिंह कवचम्। ॐ श्री गणेशाय नमः। श्रीमद्दिव्यलक्ष्मी नृसिंहाय नमः। अथ श्री लक्ष्मी नृसिंह कवच प्रारम्भः। ॐ अस्य श्री लक्ष्मी नृसिंह कवचमाला मन्त्रस्य व्यास प्रह्लाद ऋषिः शिरसि श्रीलक्ष्मी नृसिंहो देवता हृदये अनुष्टुप् छन्दः मुखे सर्वव्यापी स्तम्भवासो बीजं नाभौ श्रीः शक्तिः पादयोः गुह्यरूपधृक् कीलकं सर्वाङ्गे विनियोगः। श्रीलक्ष्मी नृसिंह प्रसाद सिद्ध्यर्थे श्रीलक्ष्मी नृसिंह कवच स्तोत्र मन्त्रराज पाठे विनियोगः। अथ करन्यासः। ॐ योगिरित्पद्मवासाय अङ्गुष्ठाभ्यां नमः। ॐ लक्ष्मी नृसिंहाय तर्जनीभ्यां नमः। ॐ स्वप्रकाशाय मध्यमाभ्यां नमः। ॐ सहस्रशीर्षाय अनामिकाभ्यां नमः। ॐ सोमसूर्याग्निलोचनाय कनिष्ठिकाभ्यां नमः। ॐ दिव्यास्त्रशोभितभुजाय करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिन्यासः। ॐ योगिरित्पद्मवासाय हृदयाय नमः। ॐ लक्ष्मी नृसिंहाय शिरसे स्वाहा। ॐ स्वप्रकाशाय शिखायै वषट्। ॐ सहस्रशीर्षाय कवचाय हुं। ॐ सोमसूर्याग्निलोचनाय नेत्रत्रयाय वौषट्। ॐ दिव्यास्त्रशोभितभुजाय अस्त्राय फट्। ॐ भूर्भुवस्वरोम्। अथ ध्यानम्। कर्पूरधाम धवलं कटकाङ्गदादि भूषं त्रिनेत्र शशिशेखरमण्डितास्याम् वामाङ्गसंश्रितरमा नयनाभिरामं चक्राब्जशङ्खसगदनं नृहरिं नमामि। नमस्कृत्य गणाधीशं सर्वविघ्ननिवारणम्। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम्। विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ स्फुरन् माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितम् स्वरित्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसंभवः। सर्वगोपिस्तम्भवासः भालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः। स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः। सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ। करौ मे देववरदो नृसिंहः पातु सर्वतः। हृदयं योगिसाध्यश्च निवासं पातु मे हरिः। मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक्। ऊरु मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम्। महोग्रह पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ। पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः। नृसिंहः पातु वायव्यां सौम्यां भीषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयतः पातु मृत्योर्मृत्युर्नृकेसरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्य संशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम्। वृश्चिकोरगसम्भूता विशापहरणं परम्। ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम्। भूर्जे वा तालपत्रे वा कवचं लिखितं शुभम्। करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। 32 सहस्राणि पठेत् शुद्धात्मनां नृणाम्। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्। तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च। प्राशयेद्यो नरो मन्त्रं नृसिंह ध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंह सदृशो भवेत्। मनसा चिन्तितं यत्तु सत्तच्चाप्नोत्य संशयम्। इति परमरहस्यसारमेतत् कवचवरं पठतीह यस्तु भक्त्या स भवति धनधान्यपुत्रभोगी। तनुविगमे समुपैति नारसिंहम्। तप्तहाटककेशान्त ज्वलत्पावकलोचन। वज्रायुधनखस्पर्श दिव्यसिंहं नमोऽस्तु ते। श्रीनृसिंहो दिव्यसिंहः सर्वाभीष्टप्रदायकः। एकवीरोद्भुतबलो मन्त्रयन्त्रकभञ्जनः। भयं नास्ति भयं नास्ति नृसिंहपदसेवनात्। सत्यं सत्यं वचो वच्मि शङ्करोऽहं त्रिलोचनः। कुतो भीतिः कुतो मृत्युः कुतस्तस्य दरिद्रता। मृत्योर्मृत्युः रमानाथो यस्य नाथो नृकेसरी। भर्जनं भवबीजानां वर्धनं सुखसम्पदां तर्जनं यमदूतानां नृहरेर्नाम गर्जनम्। माता नृसिंहश्च पिता नृसिंहो भ्राता नृसिंहश्च सखा नृसिंहः। विद्या नृसिंहो द्रविणं नृसिंहः स्वामी नृसिंहः सकलं नृसिंहः। यतो नृसिंहः परतो नृसिंहो यतो यतो यामि ततो नृसिंहः। नृसिंहदेवादपरं न किञ्चित् तस्मान् नृसिंहं शरणं प्रपद्ये। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं शरनिकर्षतैर्दिव्यसिंहं नमामि। श्रीब्रह्माण्डपुराणे नारदागस्त्यसंवादे प्रह्लादप्रोक्तं श्रीनृसिंहकवचं सम्पूर्णम्। श्रीलक्ष्मीनृसिंहकवचं सम्पूर्णम्।